यावद्विद्योदयस्तावत्तस्य विद्या खलुत्तमा द्वादशाब्धमत्ताब्दम्भा तदर्धं च तदर्धकं प्रकुर्याद् द्वादशाहं भा सङ्कल्पेन शिरोव्रतं शिरोव्रतेन यस्नात तन्तु नोपदिशितु यः तस्य विद्या विनष्टा स्यान्निर्घृणसगुरु खलु ब्रह्मवेद्या गुरुः साक्षान् खलु यथा खलु जन्मान्तरसहस्रेषु नाराये धर्मचारिणः तेषामेव खलु श्रद्धा जायते न कदाचन प्रत्युताज्ञानबाहुल्या द्वेष एव विजायते अत प्रदिप्रद्वेषयुक् तस्य नभवेदात्मवेदनं ब्रह्मवेद्योपदेशस्य साक्षादेवाधिकारिणः त एव विद्वन् ये तु स्नाता व्रतं पाशोपतं चेर्णं यैर्द्विजैराधरेण तु तेषामेवोपदेष्टव्यम् इति वेदानुशासनम् यः पशुस्तत्पशुत्वं च व्रतेनानेन सन्त्यजेत् तान् हत्वा न स पापीयान् भवेद्वदान्त त्रिपुण्ड्रधारणं प्रोक्तं जाबालैराधरेण तु त्र्यम्बकेन मन्त्रेण सतारेण शिवेन च त्रिपुण्ड्रं धारयेन्नित्यं गृहस्थाश्रममाश्रितः ॐकारेण त्रिरुक्तेन संहस् ेन सहंसेन त्रिपुण्ड्रकम् धारयेद्भिक्षुको नित्यम् यितिजाबालिकी श्रुतिः त्रियम्बकेन मन्त्रेण प्रणवेन शिवेन च गृहस्थश्च त्रिपुण्ड्रकम् मेधावीत्यादिना वापि ब्रह्मचारी दिने दिने भस्मना सजलेनापि धारये च त्रिपुण्ड्रकं ब्राह्मणो विधीनोत्पन्नस्त्रिपुण्ड्रभस्मैव तु ललाटे धारये नित्यम् तिर्यग्भस्मावघुण्टनम् सम्यक् त्रिपुण्रधर्मं च ब्राह्मणो नित्यमाचरेत् आदिब्राह्मणभूतेन त्रिपुण्ड्रम्भस्मनाधृतम् भस्मनाधृतम् यतोत्तयेव विप्रस्तु त्रिपुण्ड्रुं धारयेत्सदा भस्मनावेदसिद्धेन त्रिपुण्ड्रं देहघुण्ठनम् रुद्रलिङ्गार्चनं वापि मोहतोऽपि च न त्यजेत् त्र्यम्बकेन मन्त्रेण सतारेण तथैव च पञ्चाक्षरेण मन्त्रेण प्रणवेन तथैव च ललाटे हृदये चैव धोर्द्वन्द्वे च महामुने त्रिपुण्डम् धारयेन्नित्यम् सन्न्यासाश्रममाश्रितः त्रियायुषेन मन्त्रेण मेधावीत्यादिनाथवा गौणेन भस्मनाधार्यम् त्रिपुण्ड्रं ब्रह्मचारिणा नमोऽतेन शिवेनैव शुद्धः शुश्रूषणे रतः उद्धूलनं त्रिपुण्ड्रम् च नित्यं भक्त्या समाचरेत् अन्येषामपि सर्वेषाम् विना मन्त्रेण सुव्रत उद्दोलनं त्रिपुण्ड्रं च कर्तव्यं भक्तितो मुने भूत्यये भोद्धूलनं तिर्यक् त्रिपुण्ड्रस्य च धारणं वरेण्यं सर्वधर्मेभ्यस्तस्मान्नित्यं समाचरेत् भस्माग्निहोत्रजम्बाथ विरजाग्निसमुद्भवम् आदरेण समादाय शुद्धे पात्रे निधाय तत् प्रक्षाल्यपादौ हस्तौ च द्विराचम्य समाहितः गृहीत्वा भस्मतत्पञ्च ब्रह्ममन्त्रैशनैः शनैः प्राणायामत्रयं कृत्वा अग्निरित्यादिमन्त्रितं तैरेव सप्तभिर्मन्त्रैस्त्रिवारमभिमन्त्रयेत् ओ मापो ज्योतिरित्युक्त्वा ध्यात्वा मन्त्राणुधीरयेत् सितेन भस्मना पूर्वं शरीरकं। विपापो विरजो मर्त्यो जायते नात्र संशयः ततो ध्यात्वा महाविष्णुं जगन्नाथम् जलाधिपम् संयोज्य भस्मनातोऽयम् अग्निरित्यादिभिः पुनः विमृज्यसाम्बं ध्यात्वा च समुद्धूल्योर्द्वमस्तकं तेन भावनय ब्राह्मभूतेन सितभस्मना ललाट्टवक्षस्कन्धेषु स्वाश्रमोचितमन्त्रतः मध्यमानामिकाङ्गुष्ठैर् अनुलोमविलोमतः त्रिपुण्ड्रम् धारयेन्नित्यम् त्रिकालेष्वपि भक्तितः इति श्रीमद्देवी महापुराणे अष्टादशसहस्र्याम् संहितायाम् एकादशस्कन्धे सशीरो व्रतम् त्रिपुण्ड्रधारणवर्णनं नाम نامه دیاره.